ಮಳೆ ಇತ್ತು, ಅದಕ್ಕೆ ಬೇರೆ ಬರಕ್ಕಾಗದೆ. अस्मद्गुरुभ्यो नमः। हरिः ओम्। यश्छन्दसां वृषभो विश्वरूपः छन्दोऽद्योऽद्यमृतात् सम्भवः समेन्द्रो मेधया अमृतस्य देवनारणो भूयासं शरीरं मे विसर्जनम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधयापि श्रुतं मे गोपाय। श्री सूक्तम्। हाँ, इकड़े गोकर वड़चुत का ये शेड। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम्। यस्यां हिरण्यं विन्देयम् कामश्वं पुरुषानहम् अश्वपूर्वां रथमद्याम् हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये। श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीम्
पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीम् श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीगं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातः वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षाम् नित्यपुष्टां करीषिणी ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिम् वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीष्टयतां यशः कर्दमेन प्रजा भूता
मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरम् श्रियं वासय मे कुले आर्द्रां यः करिणीं यष्टिम् पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीम् जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिम् सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीम् जातवेदो ममावह तां महावह जातवेदः लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतम् गावो दास्योश्वान् विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पाद पद्मं मयि सन्निधत्स्व श्रियै जातश्चित श्रिय आनिर्याय श्रियं वयोजनितृभ्यो ददातु श्रियं वसान अमृतत्वमायन् भवन्ति सद्यः समिधामि तद्यूने
श्रिय एवैनं तच्छ्रियमा दधाति सन्ततमृजावषट्कृतं सन्धत्तम् सन्ततमृजावषट्कृतं You see one more time. Santatam ruchavashatkritam. Ruchavashatkritam. Now it came. You're telling. Sandhattam sandhiyate prajaya pashubhi. Ya evam vedam. Om Mahadevyai cha vidmahe. Vidmahe. Vidmahe var kodade ha. Akara barbeko. Vishnu patnyai cha dhimahi. Tanno Lakshmi prachodayat. Today we will repeat the 10th page when Vishnu Sukta. Narayana vidmahe ache. Get back. I'll tell you. Until the Popat Kunchole. He end Pat Kunchole. Second line. You see it, concentrate on what I say. Just hear properly. Vishnornukam viryani. Pravochamyah parthivani. Vimame rajagamsi. Rajagamsi. Vimame rajagamsi. Yo askabhaya duttaragam. Sadastam vichakramanaha. Tredhorugayo. Vishnu raradamasi. Vishnu prashtamasi. Vishnu shnaptre-esto. Vishnu shna shagnavatu. Vishnu shnaptre-esto pake tavatu ravatu yetva. Shnaptre-esto. Pre-esto. Shnapre-esto. Vishnu shnapre-esto. Vishnu shnaptre-esto. Good. Vishnu surasi.
विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा இங்கே தங்க ஒரு சென்டென்ஸ் அது. It's a full sentence. எல்லா பிரேக் பண்ணி சொல்லியிருந்தேன். You see the book? Page number 10. Second line. You follow. I am telling. You simply follow. Oh yeah, it is a. You know, in Samhita, the full page is a one sentence, which I am teaching in the morning. The full page will be a one sentence. That is called Samhita. Okay. Now you read later, but you hear first. You first hear. I will just read it. Vishnonakam viryaani pravocham yah parthivani vimame prajagam siyo askabaya dottaragam sadastam vichakramanaste dhorugayo Vishnu raratamasi Vishnu prishtamasi Vishnu shnaptre esto Vishnu syurasi Vishnu ardravamasi Vaishnavamasi Vishnave tva. This is one sentence. Brother John, can you read it now? You will practice, no problem. Now, bits ಹೇಳ್ತೀನಿ, you learn it, then it automatically it comes. Then you can follow. We'll go. Yes, 5 lines. Now we'll go to the next line. If I need one being partner, you see and you look at me and tell. Tadasya priyamabhipato ashyam. Tadasya priyam. Tadasya priyam. Abhipato ashyam. Naro yatra devayavo madanti. Urukramasya sahi bandhuritha. Vishnu of pade parame madhvavutsaha. Pratad Vishnu stavate Viryaya Mrugona Bhimaha Kucharo Girishtaha Yasyara Shudrishu Vikramaneshu Adhikshiyanti Bhuvanani Vishwa Aromatraya Tanuvavruddhana Nate Mahitvam Anvashnuvanti Ubhete Vidmarajasi Prithivya Vishnu Devatvam Paramasya Vitse Vichakrame Prithivim Yesha Yetam
क्षेत्राय विष्णुः मनुषे दशस्यन् ध्रुवासो अस्य कीरयो जनासः उरुक्षिदिगं सुजनिमा चकार सुजनिमा चकार त्रिर्देवः पृथिवीम् एष एताम् विचक्रमे शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा शतर्च सम्महित्वा शतर्च सम्महित्वा शतर्च सम्महित्वा now you got it. विचक्रमे शतर्च सम्महित्वा शतर्च सम्महित्वा शतर्च सम्महित्वा now last in the children महित्वा सम्महित्वा अर्चस शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा बनता शतर्च शान बिन चावरले तावरनु शतर्च सम्महित्वा करेक्ट okay very good kadebul manise government pache that's why you misspelled it palamunga pravishnurastu tavasastaviyan त्वेषग्रह्यस्य स्थविरस्य नाम अतो देवा अवन्तुनः यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदा आभ्यः
ततो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदम् पदगं सदा पश्यन्ति सूरयः दिवि वचक्षुरा ततम् तद्विप्रासो विपन्यवः जाग्रभागं सस्समिन्दते विष्णोर्यत् परमं पदम् पर्याप्य अनन्तरायाय सर्वस्तोमोतिरात्रः उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति तेन आप्नोति तेन आप्नोति सर्वं जयति. Now all the three, come on, you say Purusha Sukta. First, you take it. Usko patkonde cholle. No mistake pankudaru. There should not be any mistakes. Okay? You will try. Very good. Do it. Atyatishta-dashangulam. Dag davatva. Atyatishta-dashangulam. Bhutanyakshavavyam Utamritasyesanah Yadannenadikrovati Ekadavadasya mahima Aduchayasya purusha Adokosya vishvasutani Viparasya vidantavi Vipadutai purusha
सप्तास्य संसविदयः त्रिसप्तसप्तसप्तसप्ताः देवाय यज्ञन्तन्मानाः अवन्दन् पुरुषं पशुं स यज्ञं पुरुषयन्त्रौषण्ये पुरुषं जातमग्रहः देवदेवाय जन्ता साध्याऋषयश्च ये तस्मादेशासर्वभूतः सम्भृतं वृषभाज्यं पशुभस्ताश्चक्रे वायुव्याने अरण्यान् ग्राम्याश्रये तस्मादेव्याः सर्वभूतः ऋचः चन्द्रावत्सिरे तस्मात् यजस्तस्मादजायत तस्मादश्वाजायन्त ये के बाहुर्यज्ञिरे तस्माज्जाताजावयः यत्पुरुषः प्रतिदाविकल्पयन् मुखं किमस्य कौ बाहु ब्राह्मणस्य मुखमासी बाहुराजन्यकृतः पूरुतरस्यैष्यः पद्माधुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः अजायत मुखादिन्द्रश्चाग्निश्च शीर्षोऽधो समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् पुरुषं महान्तम् तमसस्तु पारे सर्वाणि पुष्पाणि विचित्य भीतः नामानि कृत्वा चक्रप्रविद्वान् विशस्ततस्रः तमेवं विद्वान् अमृतैः भवति पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि व्रतमान्यासन् देहनाथं महिमानः सचिन्ते यत्र पूर्वे साध्या सन्ति देवाः पुरुषः पुरुषः पुरोग्रतो जायत जायावदि पुरुषः अन्यत्र पुरुषः अभ्यः सम्भूतः पृथिव्यै तस्य तत्त्वादिगतरूपमेति तत्पुरुषस्य विश्वमाजम् तमसः परस्तात् तमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते क्षणाय प्रजापतिश्च विद्यते अजायमानो भक्ता विजायते तस्य विदितं परिजानन्ति मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वैयो देवेभ्यो जातः नमो ब्रह्मणे रुचं भ्राम्यं जनयन्तः देवाग्रे कृतगमम् यस्त्वैवं
यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्मशे ह्रीश्चते ह्री क्रावत्तु ह्रीश्चते आस्ते नक्षत्राणि रूपम् अश्विनोऽव्याप्तम् सर्वं मनिषा जायते वशे सप्तज नमो ब्रह्मणे धारणं मे अस्त्वनिराकरण धारयिता भूयासं कर्णयो श्रुतम् माच्योढ्वं ममामुष्यवो हरिः ओम श्री कृष्णार्पणमस्तु. See, still another 2-3 minutes are there. 8:45.